कौशिकगोत्रोद्भवस्य श्वेता कन्नन्नामधेयस्य नारिकेलफलं समर्पयामि। देवाल आचार्यगोत्रोद्भवस्य यतिन् कोट्वल् नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य सुभाग्यवर्धन् नामधेयस्य नारिकेलफलं समर्पयामि। अक्षतुल् नामधेय गोत्रोद्भवस्य पुष्पाल सुनील् कुमार् नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य मार्को क्लौड् कोरड् नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य ऋष्वन् तेजोल् नामधेयस्य नारिकेलफलं समर्पयामि। कौशिकगोत्रोद्भवस्य श्वेता कण्णन् नामधेयस्य पुष्पं समर्पयामि। काश्यपगोत्रोद्भवस्य सौभाग्यवर्धन् नामधेयस्य पुष्पं समर्पयामि। यजमानस्य कौशिकगोत्रोद्भवस्य श्वेता कण्णन् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य हीना अशोक् नागन् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। गार्ग्यगोत्रोद्भवस्य अङ्कुर सत्यं नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। देवाल आचार्य गोत्रोद्भवस्य यतिन् कोत्वाल् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य सौभाग्यवर्धन् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। अक्षन्तुल् नामधेय गोत्रोद्भवस्य पुष्पपाल सुनील् कुमार अक्षन्तुलो नाम गोत्रोद्भवस्य पुष्पाल सुनील् कुमार नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य अभिषेक चतुर्जी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। कालिवील गोत्रोद्भवस्य श्रीनिवास नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। अन्यजमानस्य काश्यपगोत्रोद्भवस्य मार्को क्लौड् कोरेड् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। वृषभगोत्रोद्भवस्य श्रीगिरि अनिल् कुमार् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। आनन्दऋषिगोत्रोद्भवस्य जगन्नाथन् मण्डल नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। रागिगुरु गोत्रोद्भवस्य हरीश कुमार नामधेयस्य गणेशाभि पुरोहित नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। गोत्रोद्भवस्य श्वेता कण्णन् नामधेयस्य मोदकं समर्पयामि। आं कौशिकगोत्रोद्भवस्य श्वेता कण्णन् नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य कन्निका भण्डारी नामधेयस्य मोदकं समर्पयामि। विष्णुगोत्रोद्भवस्य राजेश नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य हीना अशोक नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य सौभाग्यवर्धन् नामधेयस्य मोदकं समर्पयामि। ओम काश्यप अक्षन्तल् नाम गोत्रोद्भवस्य पुष्पफल सुनील् कुमार नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य मार्को क्लौडियो कोरड् नामधेयस्य मोदकं समर्पयामि। वृषभगोत्रोद्भवस्य श्रीगिरि अनिल् कुमार नामधेयस्य मोदकं समर्पयामि। रागिगुरुगोत्रोद्भवस्य हरीश कुमार गणेश भाई बाल पुरोहित नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य अश्विनी नक्षत्र मीनराशुञ्जातस्य सत्यनारायण नामधेयस्य मोदकं समर्पयामि। मानस्य कौशिकगोत्रोद्भवस्य। श्वेता कण्णन् नामधेयस्य ओम लड्डुं समर्पयामि। ओम अन्यजमानस्य देवाल आचार्य गोत्रोद्भवस्य यतिन् कोत्वाल् नामधेयस्य लड्डु ओम लड्डुकं समर्पयामि। ओम काश्यपगोत्रोद्भवस्य सौभाग्यवर्धन नामधेयस्य नाम लड्डुकं समर्पयामि। अक्षान्तुलगोत्रोद्भवस्य पुष्पफला सुनील कुमार नामधेयस्य लड्डुकं समर्पयामि। रायगुरुगोत्रोद्भवस्य हरीश कुमार गणेश बाल रोहित नामधेयस्य लड्डुकं समर्पयामि। अस्य यजमानस्य गौतमगोत्रोद्भवस्य सुनील पंडित नामधेयस्य पुष्पं समर्पयामि। भारद्वाजगोत्रोद्भवस्य सुभदत्त नामधेयस्य पुष्पाणि समर्पयामि। वासुदेव गोत्रोद्भवस्य जयकृष्ण के नामधेयस्य पुष्पाणि समर्पयामि। हुण्डै गोत्रोद्भवस्य विशाल हुण्डै नामधेयस्य पुष्पाणि समर्पयामि। इनुमेल गोत्रोद्भवस्य श्रीनिवास मडिन्निल् नामधेयस्य पुष्पाणि समर्पयामि। गोदुमूरु गोत्रोद्भवस्य अभिषेक जयन् नामधेयस्य पुष्पाणि समर्पयामि। भारद्वाज गोत्रोद्भवस्य प्रियाकरी मुखर्जी नामधेयस्य पुष्पाणि समर्पयामि। वैट्पाल गोत्रोद्भवस्य अरुण चैतन्य जामी नामधेयस्य पुष्पाणि समर्पयामि। कौशिक गोत्रोद्भवस्य ओम ओपी रमणी डॉक्टर प्रिया नामधेयस्य पुष्पाणि समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य पुष्पाणि समर्पयामि। काश्यपगोत्रोद्भवस्य आल्फ्रेडो रोडिच् अब्राम्स् नामधेयस्य पुष्पाणि समर्पयामि। अमित भट् नामधेयस्य पुष्पाणि समर्पयामि। अस्य यजमानस्य गोत्रोद्भवस्य काश्यपगोत्रोद्भवस्य मार्को रौडियो करोडि नामधेयस्य मोदकं नारिकेलं समर्पयामि। अस्य यजमानस्य गौतम गोत्रोद्भवस्य सुनील पंडित नामधेयस्य नारिकेलफलं समर्पयामि। भारद्वाज गोत्रोद्भवस्य सुधा दत्त नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य मनीषा कटारिया नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य अर्जुन जी नामधेयस्य नारिकेलफलं समर्पयामि। वासुदेव गोत्रोद्भवस्य ओम जयकृष्ण के नामधेयस्य ओम नारिकेलफलं समर्पयामि। हुण्डै गोत्रोद्भवस्य विशाल हुण्डै नामधेयस्य ओम नारिकेलफलं समर्पयामि। इनुमेल गोत्रोद्भवस्य श्रीनिवास माढिनी नामधेयस्य ओम नारिकेलफलं समर्पयामि। गुंडुमोर गोली गोत्रोद्भवस्य अभिषेक जैन नामधेयस्य नारिकेलं समर्पयामि। अस्य यजमानस्य भारद्वाज गोत्रोद्भवस्य प्रियाकरी मुखर्जी नामधेयस्य नारिकेलं समर्पयामि। देवाल आचार्य नामधेयस्य गोत्रोद्भवस्य पंकज कोत्वाल नामधेयस्य नारिकेलं समर्पयामि। पैड्पाल गोत्रोद्भवस्य अर्जुन अरुण चैतन्य जामिन् नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य नारिकेलफलं समर्पयामि। अल्फाडियो रोड्रिच अब्राम्स् नामधेयस्य अमित नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य अमित भट् नामधेयस्य नारिकेलफलं समर्पयामि। काश्यपगोत्रोद्भवस्य शची 84 नामधेयस्य नारिकेलफलं समर्पयामि। गोत्रोद्भव काश्यपगोत्रोद्भवस्य अर्जुन नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। इनुकुलगोत्रोद्भवस्य साई गौतम नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य मार्को क्रोडियो करोड् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। गौतम गोत्रोद्भवस्य सुनील पंडित नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। गार्ग्यगोत्रोद्भवस्य अंकुर सत्यम नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाजगोत्रोद्भवस्य सुधादत्त नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य विशाल कुमार पट्वल नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य अनिरुद्ध राजगोपाल नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य मनीषा कटारिया नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य अर्जुन जी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। अरुण गोत्रोद्भवस्य दिग्विजय सिंह नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। वसुदेव नाम गोत्रोद्भवस्य जया कृष्ण के नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। जंदाल गोत्रोद्भवस्य बालाजी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। स्वर्णा गोत्रोद्भवस्य अमरजित शुक्ला नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। शुक्लानि गोत्रोद्भवस्य देवाशिष नागनामधेयस्य दूर्वाङ्कुराणि समर्पयामि। हुण्डै गोत्रोद्भवस्य विशाल हुण्डै नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। सिंगल गोत्रोद्भवस्य देवाशिष मितुर्का नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाज गोत्रोद्भवस्य गणेश वंदना नैभ्या गोत्रो नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। प्रार्थना नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाज गोत्रोद्भवस्य नेहा अभिजित् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। निरञ्जन गोत्रोद्भवस्य कपिल कौस्वामी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य अमित वन्धवानी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। इनुमेलगोत्रोद्भवस्य श्रीनिवास मन्दिनी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। गौडो मोर् गोल गोत्रोद्भवस्य अभिषेक जैन नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। शाण्डिल्यगोत्रोद्भवस्य सौरभ लाहा नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य सन्तोष नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाजगोत्रोद्भवस्य प्रियाकरी मुखर्जी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। देवालाचार्यगोत्रोद्भवस्य पंकज कोत्वाल नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाजगोत्रोद्भवस्य अश्विन्यक्षत्रे मेषराशुञ्जातस्य सत्यनारायण नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। पैठपालगोत्रोद्भवस्य अर्जुन चैतन्य जामी गोत्रोद्भव नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाजगोत्रोद्भवस्य नेहा अभिजित् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। शंसिया गोत्रोद्भवस्य वारुण कुमार नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। कौशल गोत्रोद्भवस्य ओं पी रमणी प्रिया नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। भारद्वाज गोत्रोद्भवस्य मिथुन मंड्या एस आराध्या नामधेयस्य आर्द्रा नक्षत्रे मिथुराशुञ्जातस्य दिव्याश दूर्वाङ्कुराणि समर्पयामि। कटीर्या गोत्रोद्भवस्य दिव्यांश चन्दन नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। श्री विष्णुगोत्रोद्भवस्य खड्गावाम आश्लेष नक्षत्र खड्गराशुञ्जातस्य दिनेश कुमार। कौण्डारी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। सन्धिल्यानां शाण्डिल्यगोत्रोद्भवस्य राजा कौशल सोनी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। अल्फ्रेडो रोधिश् अम्राज् नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य अमित भट्ट नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य सचि चौरासी नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। ओम अद्यजमानस्य यनुकुलगोत्रोद्भवस्य साई गौतम नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य मार्को क्रोडियो कोराडि नामधेयस्य मोदकं समर्पयामि। गौतमगोत्रोद्भवस्य सुनील पंडित नामधेयस्य मोदकं समर्पयामि। गार्गगोत्रोद्भवस्य अंकुर सत्यं नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य सुधा दत्त नामधेयस्य दूर्वाङ्कुराणि समर्पयामि। काश्यपगोत्रोद्भवस्य विशाल कुमार पट्वाल नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य अनिरुद्ध राजगोपाल नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य मनीषा कटारिया नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य अर्जुनजी नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य फ्रान्सिस विक्टोरिया नामधेयस्य मोदकं समर्पयामि। आरुण गोत्रोद्भवस्य दिग्विजय सिंह नामधेयस्य मोदकं समर्पयामि। वासुदेव गोत्रोद्भवस्य जयकृष्णान् के नामधेयस्य मोदकं समर्पयामि। स्वर्णगोत्रोद्भवस्य अमरजीत शुक्ला नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य दिनेश पाण्ड्य नामधेयस्य मोदकं समर्पयामि। हुण्डै गोत्रोद्भवस्य विशाल हुण्डै नामधेयस्य मोदकं समर्पयामि। विश्वकर्म गोत्रोद्भवस्य मुरलीधरन् नामधेयस्य मोदकं समर्पयामि। सिंगालगोत्रोद्भवस्य देवशिष् मितुट् नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य गणेश वन्दना नैभर पुरोहित प्रार्थना नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य नेहा अभिजित् नामधेयस्य मोदकं समर्पयामि। निरञ्जनगोत्रोद्भवस्य कपिल गोस्वामी नामधेयस्य मोदकं समर्पयामि। इनुमेलगोत्रोद्भवस्य श्रीनिवास मण्डेनैनी नामधेयस्य मोदकं समर्पयामि। गोधूमोर् गोली गोत्रोद्भवस्य अभिषेक जैन नामधेयस्य मोदकं समर्पयामि। बस्वत् गोत्रोद्भवस्य जया मुखर्जी नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य सन्तोष नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य प्रतिभा नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य श्वेतली उज्ज्वल नामधेयस्य मोदकं समर्पयामि। धनिष्ठा नक्षत्रे कुम्भराशुञ्जातस्य भारद्वाजगोत्रोद्भवस्य प्रियकरे मुखर्जी नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य अश्विनी नक्षत्रे मेषराशुञ्जातस्य सत्यनारायण नामधेयस्य काश्यपगोत्रोद्भवस्य पैडपालगोत्रोद्भवस्य अरुण चैतन्य जामी नामधेयस्य मोदकं समर्पयामि। ಅದು ಹೇಳಿಲ್ಲ. काश्यपगोत्रोद्भवस्य सम्पा मुखर्जी नामधेयस्य ओम अन्ये मोदकं समर्पयामि। अस्य यजमानस्य विश्वामित्रगोत्रोद्भवस्य कयाटोन आल्डो वल्भन् नामधेयस्य मोदकं समर्पयामि। वत्सगोत्रोद्भवस्य राजीव जै नामधेयस्य राजीव जहा गो नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य समृद्ध कोमार्टन् नामधेयस्य मोदकं समर्पयामि। भारद्वाजगोत्रोद्भवस्य तुलाराशञ्जातस्य वृश्चिकराशे तुलनराशञ्जातस्य कार्तिक मध्यनामधेयस्य मोदकं समर्पयामि। कातीर्यगोत्रोद्भवस्य दिव्यांश चन्दन् नामधेयस्य मोदकं समर्पयामि। विष्णुगोत्रं गोत्रोद्भवस्य कर्कटराशे आश्लेषनक्षत्रं जातस्य दिनेश कुमार कौण्डोरी नामधेयस्य कौण्डगोरी नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य सुरजित् शाकर् नामधेयस्य मोदकं समर्पयामि। गुरुगोत्रोद्भवस्य रणधीर सिंह नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्नामधेयस्य मोदकं समर्पयामि। कौण्डिल्यगोत्रोद्भवस्य प्रियुष चौरन्नामधेयस्य मोदकं समर्पयामि। अल्फाडियो रोडियस् अब्राम्स् नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य अमित भट् नामधेयस्य मोदकं समर्पयामि। काश्यपगोत्रोद्भवस्य सचीश चौरासिया नामधेयस्य मोदकं समर्पयामि। ओम काश्यपगोत्रोद्भवस्य अर्जुन जी नामधेयस्य लड्डुं समर्पयामि। काश्यपगोत्रोद्भवस्य मार्को क्लोडियो करोडी नामधेयस्य लड्डुं समर्पयामि। भारद्वाजगोत्रोद्भवस्य सुधादत्त नामधेयस्य लड्डुकं समर्पयामि। काश्यपगोत्रोद्भवस्य अर्जुन नामधेयस्य लड्डुकं समर्पयामि। वासुदेवगोत्रोद्भवस्य जयकृष्ण नामधेयस्य लड्डुकं समर्पयामि। इनुमेलगोत्रोद्भवस्य श्रीनिवास मंडेनी नामधेयस्य लड्डुकं समर्पयामि। गौडु मोर गोल गोत्रोद्भवस्य अभिषेक जैन नामधेयस्य लड्डुकं समर्पयामि। काश्यपगोत्रोद्भवस्य सन्तोष नामधेयस्य लड्डुकं समर्पयामि। देवाल आचार्यगोत्रोद्भवस्य पंकज कोत्वाल नामधेयस्य मोदकं लड्डुकं समर्पयामि। पैडपालगोत्रोद्भवस्य अरुण चैतन्य जामी गोत्रो नामधेयस्य लड्डुकं समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य लड्डुकं समर्पयामि। कोण्डारिगोत्रोद्भवस्य प्रियुष चौहान नामधेयस्य लड्डुकं समर्पयामि। काश्यपगोत्रोद्भवस्य अफ्रीडो रोड्रिग्स् अब्राम्स् नामधेयस्य लड्डुकं समर्पयामि। काश्यपगोत्रोद्भवस्य अमित भट् नामधेयस्य लड्डुकं समर्पयामि।